शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम्। प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे। यन्नत्वा कृतकृत्या स्युस्तन्नमामि गजाननम्। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालाम् दधाना। हस्तेनैकेन पद्मम् सितमपि च शुकम् पुस्तकम् चापरेण। भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना। सा मे वाग्देवतेयम् निवसतु वदने सर्वदा सुप्रसन्ना। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परम् ब्रह्म तस्मै श्रीगुरवे नमः। कूजन्तम् राम रामेति मधुरम् मधुराक्षरम्। आरुह्य कविताशाखाम् वन्दे वाल्मीकिकोकिलम्। वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः। शृण्वन् रामकथानादम् को न याति पराम् गतिम्। यः पिबन् सततम् रामचरितामृतसागरम्। अतृप्तस्तम् मुनिम् वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतवाराशिम् मशकीकृतराक्षसम्। रामायण महामाला रत्नम् वन्दे नीलात्मजम्। अञ्जनानन्दनम् वीरम् जानकीशोकनाशनम्। कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलम् सलीलम् यः शोकवह्निम् जनकात्मजायाः। आदाय तेनैव ददाह लङ्काम् नमामि तम् प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमनीय विग्रहम्। पारिजाततरुमूलवासिनम् भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम्। बाष्पवारि परिपूर्णलोचनम् मारुतिम् नमत राक्षसान्तकम्। मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम्। वातात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शिरसा नमामि। यः कर्णाञ्जलिसम्पुटैरहरहः सम्यक् पिबत्यादरात्। वाल्मीकेर्वदनारविन्दगलितम् रामायणाख्यम् मधु। जन्मव्याधिजराविपत्तिमरणैरत्यन्तसोपद्रवम्। संसारम् स विहाय गच्छति पुमान् विष्णोः पदम् शाश्वतम्। तदुपगतसमाससन्धियोगम् सममधुरोपनतार्थवाक्यबद्धम्। रघुवरचरितम् मुनिप्रणीतम् दशशिरसश्च वधम् निशामयध्वम्। वाल्मीकिगिरिसम्भूता रामसागरगामिनी। पुनातु भुवनम् पुण्या रामायण महानदी। श्लोकसारसमाकीर्णम् सर्गकल्लोलसङ्कुलम्। काण्डग्राहमहामीनम् वन्दे रामायणार्णवम्। वेदवेद्ये परे पुंसि जाते दशरथात्मजे। वेदः प्राचेदसादासीत् साक्षाद्रामायणात्मना। वैदेही सहितम् सुरद्रुमतले हैमे महामण्डपे। मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वम् मुनिभ्यः परम्। व्याख्यान्तम् भरतादिभिः परिवृतम् रामम् भजे श्यामलम्। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः। शत्रुघ्नो भरतश्च पार्श्वदलयोर्वाय्वादिकोणेषु च। सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान्। मध्ये नीलसरोजकोमलरुचिम् रामम् भजे श्यामलम्। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः।